30th दशकं शक्रेण सम्यति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीन सुरां त्रिलोकीं चक्रे वशे स तव चक्रमुखात् अभितः पुत्रार्तिदर्शनवशात् आदितिर्विषण्णाः तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं सा द्वादशाहम् आचरत् त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेः अमुष्याः श्यामश्चतुर्भुज वपुः स्वयम् आविरासीः नम्रां च ताम् इह भवत् तनयो भवेयं गोप्यं मदीक्षणम् इति प्रलपयासीः त्वं काश्यपे तपसि सन्निधत्तदानीं प्राप्तोऽसि गर्भम् आदितेः प्रणुते विधात्रा प्रासूत च प्रकट वैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमं तम् अभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततूर्यघोषे बद्ध्वाञ्जलिं जय जय इति नुतः पितृभ्यां त्वं तत्क्षणे पटुतमं वटुरूपम् आधाः तावत् प्रजापतिमुखैः उपनीयमौञ्चीः दण्डाजिनाक्ष वलयादिभिः अर्च्यमानः ते दीप्यमान वपुरीश कुताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भावि महिमोचित गौरवं प्राग् व्यावृण्वतेव धरणीं चलयासीः छत्रं परोष्ममदिरणार्थम् इव आदधानो दण्डं च दानव जनेषु इव सन्निधातुं तां नर्मदोत्तरतटे हयमेधशालाम् आसेदुषी त्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनु सनत्कुमारो योगी नुको अयम् इति शुक्रमुखैः शशङ्खे आनीतम् आशु भृगुभिः महसाभिभूतैः त्वां रम्यरूपम् असुरः पुलकावृताङ्गः भक्त्या समेत सुकृती परिणिज्य पादौ तत्तोऽयम् अन्वधृतमूर्धनि तीर्थतीर्थं प्रह्लाद वंशजतया कृतिभिर्द्विजेषु विश्वासतोऽनुतदितं दितिचोऽभिलेभे यत्ते पदाम्बु गिरिशस्य शिरोभिलाल्यं सत्वं विभो गुरुपुरालय पालयेथाः। 31st दशकं प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात् सर्वथा अपि त्वाम् आराधयन् अजितरचयन्
अञ्जलिं सञ्जगाद मत्तः किं ते समभलशितं विप्रसूनो वद त्वं व्यक्तं भक्तं भवनमवनीं व्यापि सर्वं प्रदास्ये ताम् अक्षीणां बलिगिरम् उपाकर्ण्य कारुण्यपूर्णो अपि अस्य उत्सेकं शमयितुमना दैत्यवंशं प्रशंस भूमिं पादत्रय परिमितां प्रार्थयामासिथ त्वं सर्वं देहि इति तु निगदिते कस्य हास्यं न वा स्यात् विश्वेशं मां त्रिपदम् इह किं याचसे बालिशः त्वं सर्वां भूमिं वृणु किम् अमुना इति आलपत्वां सदृप्यन् यस्माद्दर्पात् त्रिपद परिपूर्त्यक्षमः क्षेपवादान् बन्धं च असौ अगमत् अतदर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैः न अपि तुष्येत् इत्युक्ते अस्मिन् वरद भवते दातुकामेऽथतोऽयं दैत्य आचार्यः तव खलु परीक्षार्थिनः प्रेरणार्थं मामादेयं हरिः अयम् इति व्यक्तमेवाबभाषे याचति एवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्यामि एव स्थिरम् इति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयत्तोऽयपूर्वम् निस्सन्देहं दितिकुलपतौ त्वयि अशेषार्पणं तत् व्यातल्वाने मुमुचुः ऋषयः सामराः पुष्पवर्षं दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैः उच्चैः अवृधत् अवधीकृत्य विश्वाण्डभाण्डं त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवो असौः कुण्डीतो यैः असिचत् अपुनात् यज्जलं विश्वलोका हर्षोत्कर्षात् सुबहुननृते केचरैः उत्सवे अस्मिन् भेरिं निघ्नन् भुवनम् अचरत् जाम्बवान् भक्तिशाली तावत् दैत्याः तु अनुमतिमृते भर्तुरारब्धयुद्धः देवोपेतैः भवत् अनुचरैः सङ्गता भङ्गमाप कालात्मा अयं वसति पुरतो यद्वशात् प्राग्जिताः स्मः किं वो युद्धैः इति बलिगिरा तेथ पातालमापुः पाशैबद्धं पतकपतिना दैत्यम् उच्चैरवादीः तार्तीकं दिश मम पदं किं न विश्वेश्वरो असि पादं मूर्ध्नि प्रणय भगव नित्यकम्पं वदन्तं प्रह्लादः तं स्वयम् उपगतो मानयन् अस्त्वते त्वां दर्पोच्छित्ते विहितम् अखिलं दैत्यसिद्धोऽसि पुण्यैः लोकः ते अस्तु त्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं
भज च पुनः इति अन्वगृह्णाबलिं तं विप्रैः सन्तानितमखवरः पाहि वातालयेश।